नमस्कारः। अहमस्मि देवोरा। सर्वेषां मम यूट्यूब् चैनल् प्रति स्वागतं। नद्यां किं किं भवन्ति? कच्छपः, मीनः, सर्पः भवन्ति। कच्छपस्य विषये एकां कथां ज्ञास्यामः। एकस्मिन् नदीतीरे वृक्षाणि सन्ति। एकस्मिन् वृक्षस्य छायायाम् एकः कच्छपः विश्रान्तिं स्वीकरोति स्म। वृक्षस्य शाखायां नीडस्थं पक्षिणं दृष्ट्वा सः उक्तवान्, भवतः गृहम् एतावत् दुष्टम् अस्ति, भग्नशाखाभिः निर्मितम् अस्ति। वृष्टिः वा वायुः वा आगच्छत् चेत् जीविष्यति वा? भवतः नीडं रक्षणं करिष्यति? किं दुर्बलमस्ति? भवता स्वयमेव तस्य निर्माणार्थं परिश्रमः कर्तव्यः। मम उपरि पश्यतु, स्थितं नीडं कियत् दृढत्वमस्ति, अन्यात् नीडम् एतादृशं दृढं नास्ति इति उक्त्वा अपहासितवान्। कच्छपस्य वचनं श्रुत्वा सः पक्षी उक्तवान्, मया निर्मितस्य नीडस्य मम समग्रपरिवारस्य च स्थानमस्ति, परन्तु भवतः नीडेन कोऽपि स्थानमस्ति वा? भवान् अन्यस्य रक्षणं न करोति। यदि भवतः निवर्तनं भवति तर्हि भवतः प्राणान् न रक्षति। भवतः नीडस्य तुलनेन मम नीडम् अतीव मूल्यवान् अस्ति। अतः किं कुर्युः? अहमेव श्रेष्ठः इति न चिन्तनीयम्। धन्यवादः।